प्रति अक्टोबर मासस्य द्वितीय दिनाङ्के समग्र देशे आनन्देन सह गान्धी जयन्ती पालनं भवति। कारणम् एषः दिवसः भारत मातुः एकः सुयोग्य सन्तानः मोहनदास करमचन्द गान्धी अथवा अस्माकम् अति आदर्शस्य बापूजी महोदयस्य पुण्यजन्मतिथि भवति। बापूजी 1869 मध्ये गुजरातस्य पोरबन्दर नामक स्थाने जातः। तस्य पितुः नाम आसीत् करमचन्द गान्धी, मातुः नाम पुतलीबाई। तस्य पिता प्रसिद्ध बैरिस्टर आसीत्, माता श्रीभुवनी आसीत्। गान्धीजी लण्डन मध्ये वकिलाती पठितवान्। 21 वर्षं यावत् वकिलाती कार्य कृतवान्। 1915 मध्ये आफ्रिकात् प्रत्यावर्तन